गणेशाय नमः। अथ श्री लक्ष्मीस्तोत्रम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्टतालुका इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमेश्वरयुक्तां च विद्यावन्तां यशस्विनं। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रियां हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत् कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वां पुण्यां सर्वदेवैः कृतां शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रां वैष्णवं चिरजीविनां परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वां पुण्यां सर्वदेवैः कृतां शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रां वैष्णवं चिरजीविनां परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका। इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं। सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमेश्वरयुक्तां च विद्यावन्तां यशस्विनं। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदं। समस्व भगवत्यम्ब समाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका। इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं। सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं। परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। राशीश्वरधी देवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्टतालुका। इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतां शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं। सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रां वैष्णवं चिरजीविनां। परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। राशीश्वरधी देवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने। शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वां पुण्यां सर्वदेवैः कृतां शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रां वैष्णवं चिरजीविनां परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशेश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वां पुण्यां सर्वदेवैः कृतां शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रां वैष्णवं चिरजीविनां परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्टतालुका। इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं। सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनां। परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदं। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्टतालुका। इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमेश्वरयुक्तां च विद्यावन्तां यशस्विनं। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवाम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्टतालुका इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतां शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमेश्वरयुक्तां च विद्यावन्तां यशस्विनं। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवाम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका। इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं। सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनां। परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदं। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वरधीदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने सतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका। इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभां। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं। सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनां। परमेश्वरयुक्तां च विद्यावन्तां यशस्विनां। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियां। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवाम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वरधी देवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वां मर्त्यलक्ष्मीश भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने सतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने। कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्ता देवता सर्वा मुनयो मनवस्तथा। रुरुदुर्नम्रवदना शुष्ककण्ठोष्टतालुका इति लक्ष्मीस्त्वां पुण्यं सर्वदेवैः कृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुषितां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमेश्वरयुक्तां च विद्यावन्तां यशस्विनं। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रियां हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवाम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वत् धर्ममोक्षसुहृत्प्रदम्।